सहस्रनामस्तोत्रम्। श्रीजगन्नाथाय नमो नमः। युधिष्ठिर उवाच यस्य प्रसादतं सर्वं यस्तु विष्णुपरायणः यस्तु धाता विधाता च यस्य सतं परो भवेत् यस्य मायामयं जालं त्रैलोक्यं सचराचरं मर्त्याश्चन्द्रोगतृष्णायां भ्रामयत्यपि केवलम्। नमाम्यहं जगत्प्रीत्या नमामि च जगत्पतेः। बृहत्या कथितं यच्च तन्मे कथय साम्प्रतम्। भीष्म उवाच युधिष्ठिर महाबाहो कथयामि शृणुष्व मे। जगन्नाथस्य नामानि पवित्राणि शुभानि च। मायया यस्य संसारो व्यापृतः सचराचरः यस्य प्रसादाच्च ब्रह्माण्डं सृष्ट्वा पाति च सर्वदा। ब्रह्मादिदश दिक्पालान् माया विमोहयत् खलु। यस्य चेष्टा वरोहश्च ब्रह्माण्डखण्डगोचरः दयवाममताजस्य सर्वभूतेषु सर्वगः। सत्यधर्मविभुस्तस्य जगन्नाथस्य सर्वतः कथयामि सहस्राणि नामानि तव चानघ। अथ श्रीजगन्नाथस्य सहस्रनामस्तोत्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः। श्रीजगन्नाथ देवता श्रीभागवतो जगन्नाथस्य प्रीतये विनियोगः। ध्यानम् नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थम् सर्वालङ्कारयुक्तं नवघनरुचिरं संयुक्तं चाग्रजेन। भद्राया वामपार्श्वे रथचरणयुतं ब्रह्मरुद्रेन्द्रवन्द्यम्। देवानां शारमीशं स्वजनपरिवृतं ब्रह्मदारु स्मरामि। ब्रह्मदारु स्मरामि। ब्रह्मदारु स्मरामि।
सच्चिदानन्दो गोविन्द परमेश्वरः विष्णुर्जिष्णुर्महाविष्णु प्रविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महिर्भर्ता महायशः महर्षि कपिलाचार्यो लोकाचारी सुरो हरिः शूरसंसारपालकः एकोनेको मम प्रियो ब्रह्मवादिमहेश्वरः द्विभुजश्च चतुर्बाहु शतबाहु सहस्रकः पद्मपत्रविशालाक्ष पद्मगर्भपरो हरिः पद्महस्तो देवपालो दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहुश्चतुराननसेवितः पद्महस्तश्चक्रपाणि शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा विश्वनाथ प्रीतिदश्च सर्वदेव प्रियङ्करः वियद्व्यापी दरुरूपश्चन्द्रसूर्यविलोचनः गुप्तगङ्गोपलब्धिश्च तुलसीप्रीतिवर्धनः जगदीश श्रीनिवास श्रीपति श्रीगदाग्रजः सरस्वतीमूलाधार शिवश्च श्रीदयानिधिः प्रजापतिर्भृगुपतिर्भार्गवो नीलसुन्दरः जोगमाया गुणारूपो जगज्योनीश्वरो हरिः आदित्यप्रलयोद्धारी आदौ संसारपालकः
प्रकाशपाणी सर्वजीवः सर्वसंसाररक्षकः देवकर्ता ब्रह्मकर्ता वसिष्ठो ब्रह्मपालकः जगत्पतिशुराचार्यो जगद्व्यापी जितेन्द्रियः महामूर्तिर्विश्वमूर्तिर्महाबुद्धि पराक्रमः सर्वबीजार्थचारी च द्रष्टवेदपति सदा सर्वजीवस्य जीवश्च गोपतिर्मरुताङ्पतिः मनोबुद्धिरहङ्कार कामादि क्रोधनाशनः विश्वबलाचारी बलोदो बलिवामनः वरहासशरच्चन्द्रः परमपरपालकः अकारादिमकारान्तो मध्योकरस्वरूपधृक् स्तुतिस्थायी सोमपाश्च स्वाहाकर स्वधाकरः मत्स्यकूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनश्रेष्ठो नृहरिर्नरपालकः वनमाली देहधारी पद्ममाली विभूषणः
बुद्धिरहङ्कारपरोऽपि च आकाशं च रविः सोमो धरित्री धरणीधर निश्चिन्तो योगनिद्राश्च कृपालु देहधारकः सहस्रशीर्षः श्रीविष्णुर्नित्यो जिष्णुर्निरालयः कर्ता हर्ता च धाता च सत्रदीक्ष्यादिपालकः कमलाक्ष्या स्वयंभूत कृष्णवर्णो वनप्रियः कल्पद्रुमपादपारी कल्पकारी स्वयं हरिः देवानां च गुरुः सर्वदेवरूपो नमस्कृतः। निगमागमचारी च कृष्णगम्य स्वयं यशः नारायणो नराणां च लोकानां प्रभुरुत्तमः जीवानां परमात्मा च जगद्वन्द्यपरो यमः भूतवासी परोक्षश्च सर्ववासी चराश्रयः भागीरथिर्मनो बुद्धिर्भवमृत्युपरिस्थितः संसारप्राणैप्रीत संसाररक्षकः सदा नानावर्णोधरो देवो नानापुष्पविभूषणः नन्दध्वजो ब्रह्मरूपो गिरिवासी गणाधिपः मायाधरो वर्णधारी योगीशः श्रीधरो हरिः महाज्योतिर्महावीर्यो बलवांश्च बलोद्भवः भूतकृद्भवनो देवो ब्रह्मचारी सुराधिपः सरस्वती सुराचार्य सुरदेव सुरेश्वरः अष्टमूर्तिधरो रुद्र इच्छामूर्ति पराक्रमः महानागपतिश्चैव पुण्यकर्मा तपश्चरः दीनपो दीनपालश्च दिव्यसिंहो दिवाकरः अनभोक्ता सभोक्ता च हविर्भोक्ता